नमस्काराः सर्वे पश्यन्ताम् अस्माकं विशिष्ट कार्यक्रमं प्रस्तोता डॉक्टर प्रसूनः। चित्रकूट स्थले बहुविध सेवा कार्यं प्रचलति। तस्य नाम अस्ति श्री सद्गुरु सेवा संघ ट्रस्ट। तत् अंतर्गते श्रीराम संस्कृत महाविद्यालयः अस्ति। संस्कृत महाविद्यालये संस्कृतस्य कार्यं प्रचलति। संस्कृत संबंधी बहु विषयाः सन्ति। अद्य मया सह पश्यन्तां सर्वे संस्कृत महाविद्यालयस्य बहूनि कार्याणि। चतुर्दिक् पर्वताः रम्याः, प्रकृतेः सुषमा अपि बहु शोभनम्। एतेषु पर्वतेषु एका नदी मन्दाकिनी अस्ति। मन्दाकिनी तटे एकम् अच्छं स्निग्धं सुष्ठु नगरं चित्रकूट नाम ख्यातम्। एतत् नगरं त्रेतायुगतः द्वापरयुगे अपि च कलियुगेऽपि अक्षुण्ण एव अस्ति। अत्रैव प्रभु श्रीराम पत्नी सीतया सह च अनुज लक्ष्मणेन सह त्रेतायुगे स्ववनवासकाले सार्ध 11 वर्षपर्यन्त निवासं कृतवान्। अधुना मध्यप्रदेशस्य च उत्तरप्रदेशस्य च सन्धिस्थले एव चित्रकूटनगरम्। चित्रकूटे नानादिग्देशात् बहुविधसन्तजनाः साधकाश्च आगच्छन्ति निवसन्ति च। महाकवि तुलसीदासः अपि चित्रकूटे बहुकालपर्यन्त निवासं कृतवान्। एकवारम् एकः महान् सन्तः श्री सद्गुरु रणछोडदासवर्यः अत्र आगत्य मानवसेवाकृत साधना आरब्धवान्। सः सन्तः अत्र नेत्रचिकित्सालयं स्थापितवान्। अनन्तरम् अरविन्द एन मफतलाल महोदयेन अत्र श्री सद्गुरु सेवा संघ ट्रस्ट इत्यस्य स्थापनां कृतवान्, यस्य नाम इदानीं श्री सद्गुरु नेत्रचिकित्सालयः इति अस्ति। इदानीं विशद पी मफतलाल महोदयः एतस्य अध्यक्षः अस्ति। ततः नेत्रचिकित्सालयेन सह शिक्षायाः चतुर्विध आयामपि स्थापितः। नर्सिंग इति शिक्षणकेन्द्रं, सङ्गणक कंप्यूटर एतस्य केन्द्रं, हिंदी माध्यमेन विद्यालयः, आङ्ग्लमाध्यमेन विद्यालयः, सङ्गीतमहाविद्यालयः, संस्कृत गुरुकुलं च। अस्मिन्नेव प्रकल्पे श्रीराम संस्कृत गुरुकुलम् अस्ति। गुरुकुले वेदानां पठन पाठनं भवति। इतोपि साहित्यस्य च व्याकरणस्य सम्यक् अध्यापनम् अत्र प्रचलति। अयं शब्दः असाधु वर्तते इति ज्ञानं भवति। संस्कृत गुरुकुले छात्राणाम् इंडोर गेम इति तादृश्य क्रीडा सामग्र्यः सन्ति, तथा चतुरंग यत् इदानीं शतरंज वदन्ति जनाः, पुनश्च कैरम बोर्ड इति क्रीडापट्टनं सामग्र्यः अपि सन्ति। अतः वक्तुं शक्यते यत् संस्कृत छात्राणां सर्वांगीण विकास हेतु अत्र बहुविध व्यवस्था कृता अस्ति। नमस्काराः नमस्काराः नमस्काराः। पश्यन्तां सर्वे एषा कक्षा वेदस्य कक्षा अस्ति। आचार्य महोदयः अस्ति अत्र। आचार्य महोदय, किं पाठयति भवान्? सर्वे छात्राः वेदपाठं करोति। वेदपाठं करोति। सत्यमेव, वेदाः संसारस्य प्रथम पुस्तकं, लिखितरूपेण प्रथम लिखित दस्तावेज इति अस्ति। भवान् एकवारं, भवान् किं पठयति? वेदः पठामि। एकवारं पठतु। हरेः ॐ समेधाग्नेन्दुवस्याताग्रेतै
बोधयतातिथिम् अस्मिन् हव्याजुहोतन सुसमिद्धायाशो। बहुत्तमं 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 बन्धु। भवान् वदतु, एषः कः वेदः? एषः शुक्लयजुर्वेदः। एषः शुक्लयजुर्वेदः। शुक्लयजुर्वेदः। एकवारं पङ्क्तिद्वयं भवान् पठतु। अस्मिन् हव्याजुहोतन सुसमिद्धायासोचिखे घृतन्ति रञ्जोतन। अस्तु, बहुत्तमं बहुत्तमं। भवान् अद्य किं पठितवान्? वेदः पठामि। मम नाम प्रसूनः। भवतः नाम किं? मम नाम धीरुमिश्रः। बहु उत्तमं। भवान् कुतः आगतः? गृहं कुत्र? भवतः गृहं? मम गृहं चित्रकूटे वा? जी। अस्तु अस्तु, उपविशतु। बहु सम्यक्। भवतः तिलकं बहु उत्तमं। सम्यक् वा? अस्तु, किं पठति भवान्? मम वेदः पठति शुक्लयजुर्वेदः। एतद् पठतु वा। तन्तवासामिद्भिरङ्गेरो घृते न वर्धयामासि बृहच्छोचाजाविष्ठिया उपतवागने हाविखमातेर्घृता चेर्जन्तु हर्जात जुखसवासा मेधो माम। बहु उत्तमं बहु उत्तमं। भवान् एकवारं वदतु वा। भवतः नाम? मम नाम अनुराग गौतम। अस्तु, किं पठितवान् अद्य? शुक्लयजुर्वेदः। कति वेदाः सन्ति? 4 वेदाः। 4। बहु उत्तमं बहु। एकवारं पङ्क्ति एतद् एषा पङ्क्तिं पठतु। तन्तवासामिधा गणेन्द्रिग्रो ते न वर्धयामासि बृहच्छोचा विष्ठाय उपतवागने हाविखमातिघृतया चैजन्तु हर्जाता जुखसवासा मिधो माम। बहु उत्तमं बहु उत्तमं। यजुर्वेदाः भागद्वयं भवति, शुक्लयजुर्वेदाः अपि च कृष्णयजुर्वेदाः। कर्मकाण्डसम्बन्धी सर्वं कार्यं मन्त्र आदि शुक्लयजुर्वेदे भवति। अतः छात्राः अत्र वेदाध्ययनं करोति चेत् शुक्लवेदाः पठन्ति अस्ति। नमस्कारः। एषा कक्षा व्याकरणस्य कक्षा अस्ति। अत्र आचार्यः अपि अस्ति, व्याकरणाचार्यः एषः वैयाकरणः अस्ति। भवतः नाम किं? मम नाम हरिओम द्विवेदी। हरिओम द्विवेदी महोदय, भवान् किं पाठयति अत्र? अहमत्र वैयाकरणसिद्धान्तकौमुद्याः पाठं। बहु उत्तमं बहु उत्तमं। वैयाकरणसिद्धान्तकौमुद्याः पाठं भवान् करोति। किं किं पाठयति भवान्? वैयाकरणसिद्धान्तकौमुद्याः अन्तर्गतं यानि खलु सूत्राणि सन्ति तेषां सर्वेषां सूत्राणाम् अध्ययनं भवति। तेन प्रकारेण वयं जानीमः यत् केन प्रकारेण शब्दानां सिद्धिर्भवति, व्याकरणे शब्दप्रक्रियायाः सञ्चालनं कथं भवति, शब्दाः केन प्रकारेण निर्मीयन्ते, तस्यापि ज्ञानं व्याकरणे नैव भवति। व्याकरणस्य महत्त्वः कः कः वदिष्यति? अस्तु, बहु उत्तमम्। मम नाम प्रसूनः। भवतः नाम किं? मम नाम श्रीशरण्यनशुक्लोऽहम्। वदतु।
व्याकरणस्य महत्त्वं। व्याकरणस्य महत्त्वं वर्तते व्याकरण अयं शब्दः साधु वर्तते, अयं शब्दः असाधु वर्तते इति ज्ञानं भवति। व्याकरण षडङ्गेषु मुख्यं वर्तते व्याकरणं स्मृतम् इति वाक्यः शिक्षायाम् आयाति। अत्र द्वितीयः श्लोकः चतुर्विंशतिः श्लोकः वर्तते। अतएव व्याकरणस्य मुख्यप्रयोजनः पञ्चप्रयोजनानि वर्तन्ते। महाभाष्यस्य प्रथम आन्निके आयाति। पाणिनिः व्याकरणशास्त्रस्य प्रवर्तकः वर्तते। पाणिनीयः गुरो उपवर्षाचार्यः नामासीत्। नव्ये संस्कृतव्याकरणे पाणिनिः अष्टाध्यायी इति ग्रन्थं रचयामास। अष्टाध्यायी ग्रन्थे अष्टाध्यायः वर्तते। तस्य प्रत्येकम् अध्याये चतुर्पादः बहुसूत्राणि सन्ति। बहुसूत्राणि सन्ति। बहुत उत्तमं। चतुर्दश प्रत्याहार महेश्वर सूत्राणि सम्बन्धी कः वदति? कोऽपि वदति चेत् वदतु। भवतः एकवारम् अभवत्, पुनः अन्य भवान् वदति। अस्तु महोदय, हाँ वदतु। यावत् स्मरणं भवति तावदेव वदतु, चिन्ता नास्ति। चेत् वैयाकरण पाणिन्याः कृत अष्टाध्यायी चतुर्दश प्रत्याहारेषु तत् नाम लिखित ऐ उण रिल लिख ए ओंग ऐ औच है परट लण एमंगर्णम जवै गर्दस जब गर्दस खपचटो कपय सक्षर हल इति महेश्वर सूत्राणि। अस्तु, बहु उत्तमम्। एकः प्रश्नः पुनः च कठिनः प्रश्नः अस्ति। व्याकरण अध्ययनात् पूर्व पाणिनि किं पठितवान्? व्याकरण अध्ययनात् पूर्व पाणिनि महोदयः कस्य विषयस्य विशेषज्ञः आसीत्? अहं वदामि चेत् गणितस्य। अद्भुतम्, आश्चर्यमस्ति वा? हाँ, आश्चर्यमस्ति। गणितस्य विशेषज्ञ महान् गणितज्ञः आसीत्, किन्तु अनन्तरं यदा गणितस्य पूर्णं भवति तथा सः उक्तवान् अग्रे किं करणीयं, तर्हि संस्कृतव्याकरणस्य अध्ययनं प्रवर्तनं च कृतवन्तः। अस्तु महोदय, बहु उत्तम, बहु सम्यक्। अत्र ज्योतिषशास्त्रस्य सम्यक् शिक्षणमपि भवति। नमस्काराः। कः विषयः चलति अत्र? ज्योतिष किं भवति? वेदानां बहु उत्तम। आचार्यः भवान् एव। मम नाम प्रसूनः। भवतः नाम किं? मम नाम शेखर शुक्लो। अत्र भवान् किं पाठयति? अहं ज्योतिषशास्त्रं पाठयामि। ज्योतिषसम्बन्धी किं पाठयति भवान्? अहं राशे नाम तस्य स्वामिनः और एवं च फलित शास्त्रमेव अहं पाठे। ज्योतिषविषयस्य महत्त्वः कः भवति? कः वदिष्यति? अस्तु, उत्थाय एव वदतु। भवतः नाम किं? मम नाम हिमांशु त्रिपाठी अस्ति। वदतु ज्योतिषस्य महत्त्वं। ज्योतिषशास्त्रं वेदाङ्गेषु नयनं स्मृतमस्ति। तथा ज्योतिषं ग्रहाणां गतिविगतितः दशान्तर्दशायाः आगामवर्ती घटनायाः पूर्वमेव ज्ञानं करणं ज्योतिषं। भवान् ज्योतिषविषयः किमर्थं पठति? अध्यापनार्थं पठामि। भवतः नाम किं? मम नाम सुधांशु पाण्डेयः अस्ति। अत्र कदारभ्य भवान् आगच्छति पठनार्थम्? अहम् अष्टमकक्षायाम् आगच्छामि। अस्तु, तो भवान् अष्टमकक्षायां पठति, ज्योतिषं पठति। भवान् किमपि वक्तुम् इच्छति? मम नाम प्रसूनः अस्ति। भवतः नाम? मम नाम ऋषिराज मिश्रा अस्ति। भवान् कुतः आगतः अत्र? अहं सत्नामण्डलान्तर्गत वसुधा ग्रामात् आगतः। बहु उत्तमं। हाँ, वदतु महोदय, किं वदति? ज्योतिषशास्त्रस्य त्रिस्कन्धः भवति। संहिता, होरा और सिद्धान्त इति त्रिहोरा भवति। अस्य ग्रन्थस्य त्रिहोरायां फलित ज्योतिष विषये सहायता भवति। अस्य रचनाकारः
महर्षि वरदराज महर्षि वराहमिहिरः अस्ति। अस्तु महोदय, बहु उत्तमः। ज्योतिषः सामान्यतः हिंदी भाषायां तु पठति, इंग्लिश भाषायामपि आङ्ग्लभाषायामपि जनाः पठन्ति, किन्तु अत्र संस्कृतस्य ज्योतिषविषयः जनाः पठन्ति, छात्राः पठन्ति, बहु सन्तोषः भवति, बहु उत्तमम्। अस्तु, बहु बहु धन्यवादः। मेघो वृकोथ मिथुनम कर्कटः सिंह कन्यके। मेघ वृक मिथुन तथा च कर्कट एवं कर्क राशि। सिंह मेघो वृकोथ मिथुनम कर्कटः सिंह कन्यके तुलाथ वृश्चिको धन्वी मकरः कुंभ मीनकौ। अत्र मेघ वृक मिथुन कर्क सिंह कन्या तुला वृश्चिक धन मकर कुंभ मीन एतानि द्वादश राशयः सन्ति। एतेषां राशीनां स्वामिनः अपि भवन्ति। तेषां मेघ वृश्चिकयोर्भौमः शुक्रो वृष तुलाधिपः। शुक्रो वृष तुलाधिपः। अत्र मिथुन कन्यायाः स्वामी बुधः अस्ति, कर्कस्य स्वामी चंद्रमा, सिंहस्य स्वामी सूर्यः भवति, तथा च वृक्ष एवं तुलायाः स्वामी शुक्रः अस्ति, मकर कुंभयोः स्वामी शनिर्भवति, तथा च धनु मीनयोः स्वामी गुरुः वर्तते इति। नमस्कार नमस्कार। साहित्यस्य कक्षा अस्ति इति दृश्यते एव। अस्तु महोदय, भवान् आचार्यः वा? अस्तु, एकवारम् अहमपि वार्तालापं करिष्यामि भवतः सह। कथय? मम नाम प्रसूनः, भवतः नाम? मम नाम देवदत्त शुक्लः। किं करोति भवान्? किं पाठयति अत्र? सम्प्रति समये साहित्यपाठं पठिष्यामः। और यद्यपि अहं व्याकरणशास्त्र अध्ययनेन शिक्षकः अस्मि। अस्तु अस्तु अस्तु, बहु उत्तमं। व्याकरणस्य शिक्षकः अस्ति, साहित्यं पाठयति, बहु उत्तमं, बहु सन्तोषः। साहित्यस्य महत्त्वं कः वदति? कोऽपि वदति वा? काव्यशास्त्र विनोदी। हाँ, कः वदति? वदतु, छात्रः कः वदति? साहित्यस्य महत्त्वं कः? साहित्यस्य महत्त्वं ये साहित्यसङ्गीतकला विहीना साक्षात् पशुः पुच्छविषाणहीना तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। अर्थात् साहित्यस्य संगीतस्य कला साक्षात् पशुः पुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। बहु उत्तमं, बहु उत्तमं। यस्य समीपे साहित्यः न भवति, कला न भवति, संगीतः न भवति, सः तो सदृश पशु एव। केवलं किं पृच्छः नास्ति, पूछ तद् नास्ति, भिन्नं तु स्वभावरूपेण पशु एव। उपविशतु महोदय। मम नाम सामर्थ्यमिश्रः। हाँ, वदतु। साहित्यस्य महत्त्वम् अस्माकं जीवनं भवति। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मृत्युलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति। येषां जीवनं न विद्यां न तपो न दानं न ज्ञानं न शीलं न गुणो न धर्मः भवति ते पृथ्वी उपरि भारः इव अस्ति वा? ते मृत्युलोके भुवि भारभूताः। भारः अस्ति, पृथ्वी भारः अस्ति। तेषां जीवनस्य किमपि उपयोगः आदि नास्ति, केवलं भाररूपेण अत्र जीवनं जीवति, तथा वा? सः मनुष्यरूपेण मृगाश्चरन्ति, सः मनुष्यः रूपेण मृगाश्चरन्ति, मृगाः चरन्ति। मम नाम्ना अनुराग गौतमः।
अहम देल्हीतः आगतः। भवान् कुतः आगतः? अहं सतना कुतः आगतः मण्डलान्तर्गते मजगाँव प्रदेशे बहु उत्तमं बहु उत्तमं। हाँ, वदतु साहित्यस्य महत्त्वं महात्म्यं। काव्यशास्त्रप्रयोगेण कालो गच्छति जीविता। एकवारं पुनः काव्यशास्त्र विनोदेन। हाँ, पुनः काव्यशास्त्रविनोदेन कालो गच्छति जीविता व्यसनेन च मूर्खाणां निन्द्रा कलहेन वा। बहु उत्तमं। हाँ, एतस्य अर्थः वदति वा? एकवारम् अहं सहायतां करोमि। हाँ, विद्वान् जनानां समयः व्यतीतं भवति। हाँ, काव्यशास्त्रेण मूर्खाणां समयः गच्छति व्यसनेन निन्द्रा कलहेन। अस्तु, तेषां समय तो नष्टं भवति, जीवन एव नष्टं। बहु उत्तमम्। उपविशतु महोदय। न चौर्यहार्यं न च राजहार्यं न भ्रातिभाज्यं न च भारकारी व्ययकृते वर्धत एव नित्यं विद्याधनं सर्वधनं प्रधानं। चौर्यहार्यं न विद्या सकनातु न राज्यहार्यं न विद्या न चौर्यहार्यं न च राजहार्यं न भ्रातिभाज्यं न च भारकारी न भारकारी विद्या न भ्रातिभाज्यं व्ययकृते वर्धत एव नित्यं विद्याधनं सर्वधनं प्रधानं सर्वप्रधानं धनम् एवं विद्याधनं सर्वधनं प्रधानम् अस्ति। बहु उत्तमं बहु उत्तमं बहु सम्यक्। हाँ, साहित्यं प्रति वदतु। मम नाम हर्ष त्रिपाठी। मम पितुः नाम श्री पुरुषोत्तम नारायण त्रिपाठी अस्ति। अहं अभिवादनशीलस्य वृद्धस्य सेवा कर्तुं विषये वक्तुम् इच्छामि। अभिवादनशीलस्य नित्यं विद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। अर्थात अभिवादनशीलस्य नित्यं वृद्धोपसेविनः नित्यं वृद्धोपसेविनः अभिवादनशीलस्य अर्थात ये जनाः अभिवादनशीलाः भवति, ये जनाः अभिवादनशीलाः भवति तस्य वृद्धाः नित्य वृद्धजनानां सेवां करोति। नित्यवृद्धजनानां सेवां करोति। आयुर्विद्या बल और यश चत्वारि वर्धन्ते। चार चीज़ बढ़ती। तस्य तेषाम् एतानि चत्वाराणि वर्धन्ते। अस्तु, बहु उत्तमं बहु उत्तमं। ज्ञानमस्ति वा? हाँ, वदतु वदतु वदतु। उपमा कालिदासश्च भारवे अर्थगौरवं दण्डिनी पदलालित्यं च माघे सन्ति त्रयो गुणाः। उपमा कालिदासश्च भारवे अर्थगौरवं दण्डिनी पदलालित्यं माघे सन्ति त्रयो गुणाः। एतस्य अर्थः कः इति जानाति वा? उपमान् कालिदासस्य इति प्रसिद्धः। वदतु। अस्माकं विषये कालिदासः नाम्नः बहुतः प्रसिद्धः वर्तते। कालिदासः उपमः अति सुन्दरः और अति सुन्दरः वर्तते। यः भारवे अर्थः गौरवमस्ति। यत् दण्डिनी पदलालित्यं माघे सन्ति त्रयो गुणाः। अस्तु, बहु उत्तमः। ये त्रयो गुणाः सन्ति तत्र माघे एव अस्ति। माघस्य साहित्ये सर्वगुणसम्पन्ने साहित्य इति मन्ये। बहु उत्तमः। बहु बहु धन्यवादः। बहु सम्यक् रूपेण साहित्यस्य महत्त्वमपि उक्तवन्तः, परिभाषा अपि उक्तवन्तः। सर्वेषां बहु धन्यवादं करोमि। पश्यन्तु, अत्र संस्कृतगुरुकुलस्य छात्राणां कृते सङ्गणकानां समूहः वर्तते। वस्तुतः वैज्ञानिकाः अपि वदन्ति यत् संस्कृतभाषा एव सङ्गणकस्य कृते बहु सरला भाषा अस्ति। अन्यच्च अत्र छात्राः क्रीडनपटनेभ्यः क्रीडन्ति। तेषां व्यक्तित्वस्य सम्यक् विकासः भवेत्, अतः एतादृशा व्यवस्था अस्ति। इतोपि मेधाविकासः कर्तुं चतुरङ्गस्य व्यवस्था अपि अस्ति।
वस्तुतः विजयाकांक्षिणः जनाः एतादृशां क्रीडाम् इच्छन्ति। अतः छात्राणां सर्वांगीण विकास कर्तुं पूर्ण व्यवस्था कृता। ग्रामः सिद्धवनम् यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीराम हरि मंदिर मिद मखर शरीरम धन शक्ति जन सेवायै यत्र च क्रीडायै वनराजा धेनुर्माता परम शिवा नित्यं प्रातः शिव गुणगानम् दीपनुति खलु शत्रुपरा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा। श्री सद्गुरु सेवा संघ ट्रस्ट अंतर्गत सांस्कृतिक स्थल चित्रकूट अत्र बहुविधि कार्याणि भवन्ति। तत्रैव संस्कृत महाविद्यालयस्य अपि कार्यकलापं भवन्तः दृष्टवन्तः। अस्माकं कार्यक्रमे एतावदेव। नमस्कारः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।